गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् अग्निर्वशुचिर्भव आदित्यायव तेजो भव विष्णुरिव श्रीमान् भव ब्रह्मैव राजुर्भव आयुराजुर्भव धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः चिरञ्जीव चिरञ्जीव सुखी भव शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति समस्तदेवता संपूर्ण अनुग्रह प्रसादेन शीघ्रमेव आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु अखण्डलक्ष्मी दिनदिनाभिवृद्धिरस्तु समस्तशुभकार्येषु सर्वदा दिग्विजयिता सिद्धिरस्तु वृत्तिरीत्या व्यापाररीत्या उद्योगरीत्या अखण्डलक्ष्मी दिनदिनाभिवृद्धिरस्तु। మీకు మీ కుటుంబ సభ్యులకి అందరికీ కూడా మకర సంక్రాంతి శుభాకాంక్షలు. ఆ పరమేశ్వరుడు అనుగ్రహం సంపూర్ణంగా ఉండాలని ప్రార్థన చేస్తూ వేదాశీర్వచనము అందిస్తున్నాను. శతమానం భవతి శతాయుః పురుషస్యతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతితిష్ఠతి. गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् अग्निर्वशुचिर्भव आदित्यायव तेजो भव विष्णुरिव श्रीमान् भव ब्रह्मैव राजुर्भव आयुराजुर्भव धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः चिरञ्जीव चिरञ्जीव सुखी भव शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति समस्तदेवता संपूर्ण अनुग्रह प्रसादेन शीघ्रमेव आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु अखण्डलक्ष्मी दिनदिनाभिवृद्धिरस्तु समस्तशुभकार्येषु सर्वदा दिग्विजयिता सिद्धिरस्तु वृत्तिरीत्या व्यापाररीत्या उद्योगरीत्या अखण्डलक्ष्मी दिनदिनाभिवृद्धिरस्तु. మీకు మీ కుటుంబ సభ్యులకి